भजामः पादुकेयाभ्याम् भरतस्याग्रजस्तदा प्रायः प्रतिप्रयाणाय प्रास्थितानि कमल्पयत् राज्यम् विहाय रघुवंशमहीः पतीनाम् पौरांश्च पादरसिकान् पृथिवीं च रक्ताम् वामेव हन्त चरणावलि सम्प्रयास्यन् आलम्बत प्रथममुत्तर कोसलेन्द्रः प्राप्ते प्रयाणसमये मणिपादरक्षे पौराहनवेक्ष्य भवती करुणप्रलापान् मञ्जुप्रणादमुखरा विनिवर्तनार्थम् रामं पदग्रहणपूर्वमयाचतेव मत्वा तृणाय भरतो मणिपादरक्षे रामेण तां विरहितां रघुराजधानीं त्वामेव सप्रणयमुज्जयिनीमवन्तीं मेने महोदयमयीं मधुरामयोध्यां रामात्मनः प्रतिपदं मणिपादरक्षे विश्वंभरस्य वहनेन परीक्षितां त्वां विश्वस्य देवि वहने विनिवेशयिष्यन् विस्रब्ध एव भरतो भवतीं ययाचे भक्त्या परं भवतु तद्भरतस्य साधोः त्वत्प्रार्थनं रघुपतौ मणिपादरक्षे केनाशयेन स मुनिः परमार्थदर्शी भद्राय देवि जगतां भवतीमवादीत् रामेवनं व्रजति पङ्क्तिरथे प्रसुप्ते राज्यापवादचकिते भरते तदानीम् आश्वासयेत् क इव कोसलवासिनस्तान् सीतेव चेत् त्वमपि साहसवृत्तिरासीः पादावनि प्रभवतो जगतां त्रयाणाम् रामादपि त्वमधिका नियतं प्रभावात् नो चेत् कथं नु भरतस्य तमेव लिप्सोः प्रत्यायनं परिपणं भवती भवित्री मन्येन युज्य भवतीं मणिपादरक्षे पार्ष्णिग्रहस्य भरतस्य निवारणार्थं रत्नाकरं सपति गोष्पदयन् विजिज्ञे रामः क्षणेन रजनीचर राजधानीं पादावनि प्रभुतरानपराधवर्गान् सोढुं क्षमा त्वमसि मूर्तिमती क्षमैव यत्त्वां विहाय निहताः परिपन्थिनस्ते देवेन दाशरथिना दशकण्ठमुख्याः वाक्ये गदीयसि पितुर्विहितेऽप्यतृप्या मातुर्मनोरथमशेषमवन्ध्ययिष्यन् मन्ये तदा रघुपतिर्भरतस्य तेने मातस्त्वयैव मणिमौलिनिवेशलक्ष्मीम् पादाम्बुजाद्विगलिताम् परमस्य पुंसः त्वामादरेण विनिवेश्य जटाकलापे अङ्गीचकार भरतो मणिपादरक्षे गङ्गाधिरूढशिरसो गिरिशस्य कान्तिम् अविकलमधिकर्तुम् रक्षणे सप्तलोक्याः रघुपतिचरणेनन्यस्तदिव्यानुभावा अभजत भरतस्त्वामञ्जसा पादरक्षे मणिमकुटनिवेशत्यागधन्येन मूर्ध्ना इयमविकलयोगक्षेमसिद्ध्यै प्रजानाम् अलमिति भरतेन प्रार्थिता मादरेण रघुपतिरधिरोगन्नभ्यषिञ्चत् स्वयं त्वाम् चरणनखमनीनां चन्द्रिका निर्झरेण प्रणयिनि पदपद्मे गाढमाश्लिष्यति त्वाम् विधिसुतकथितं तद्वैभवं ते विदन्तः अनुदिनमृषजस्त्वाम् अर्चयन्त्यग्न्यहारे रघुपतिपदरक्षे रामगिर्याश्रमस्थाः नियतमधिरुरोहत्वामनाधेयशक्तिम् निजचरणसरोजे शक्तिमाधातु कामः सकथमितरथा त्वाम् न्यस्य रामो विजह्रे दृषदुपचितभूमौ दण्डकारण्यभागे रघुपतिपदपद्माद्रत्र पीठे निवेष्टुम् भरतशिरसि लग्नाम् प्रेक्ष्यपादावनि त्वाम् परिणतपुरुषार्थः पौरवर्गस्वयं ते विधिमभजत सर्वो वन्दिवैतालिकानाम्।
अनन्यराजन्य निदेश निष्ठाम चकार पृथ्वीं चतुरर्णवान्ताम् भ्रातृयासोर्भरतस्तदा त्वाम् मूर्ध्ना वहन् मूर्तिमतीमिवाज्ञाम् यद्भ्रात्रे भरताय रङ्गपतिना रामत्वमातस्थुषा नित्योपास्य निजाङ्घ्रिनिष्क्रयतया निश्चित्य विश्राणितम् योगक्षेमवहं समस्तजगतां यद्गीयते योगिभिः पादत्राणमिदं मितं पचकता पह्नाय मे निन्हुताम् भरतस्येव ममापि प्रशमितविश्वापवाददुर्जाता शेषेव शिरसि नित्यं विहरतु रघुवीरपादुके भवती। इति श्रीपादुकासहस्रे समर्पण पद्धतिश्चतुर्थी।